श्रीयंत्रोदारक हनुमति स्तोत्रम् नमामि दूतं रामस्य सुगतं च सुरद्रुमं पीनवृत्त महाबाहुं सर्वशत्रुनिबर्हणं नानारत्न समायुक्त कुण्डलादि विभूषितं सर्वदाभीष्टदातारं सतां वै दृढमाहवे वासिनं चक्रतीर्थस्य दक्षिणस्थ गिरो सदा तुंगाम्बोधितरङ्गस्य वातेन परिशोभिते नानादेशागतः सभक्तिः सेव्यमानं नृपोत्तमः धूपदीपादि नैवेद्यः पंचखाद्यस्य शक्तितः भजामि श्री हनुमन्तं हेमकान्ति समप्रभं व्यासतीर्थ यतीन्द्रेण पूजितं प्रणिधानतः त्रिवारं यः पठे नित्यं स्तोत्रं भक्त्यादिजोत्तमः वाञ्छितं लभतेऽभीष्टं षण्मासाभयन्तरे खलु पुत्रार्थी लभते पुत्रं यशोर्थी लभते यशः विद्यार्थी लभते विद्यां धनार्थी लभते धनं सर्वथा मास्तु सन्देहो हरिः साक्षी जगत्पतिः यः करोत्यत्र सन्देहं स याति निर्यं ध्रुवम् नमामि दूतं रामस्य सुगतं च सुरद्रुमं पीनवृत्त महाबाहुं सर्वशत्रुनिबर्हणं नानारत्न समायुक्त कुण्डलादि विभूषितं सर्वदाभीष्टदातारं सतां वै दृढमाहवे वासिनं चक्रतीर्थस्य दक्षिणस्थ गिरो सदा तुंगाम्बोधितरङ्गस्य वातेन परिशोभिते नानादेशागतः सभक्तिः सेव्यमानं नृपोत्तमः धूपदीपादि नैवेद्यः पंचखाद्यस्य शक्तितः भजामि श्री हनुमन्तं हेमकान्ति समप्रभं व्यासतीर्थ यतीन्द्रेण पूजितं प्रणिधानतः त्रिवारं यः पठे नित्यं स्तोत्रं भक्त्यादिजोत्तमः वाञ्छितं लभतेऽभीष्टं षण्मासाभयन्तरे खलु पुत्रार्थी लभते पुत्रं यशोर्थी लभते यशः विद्यार्थी लभते विद्यां धनार्थी लभते धनं सर्वथा मास्तु सन्देहो हरिः साक्षी जगत्पतिः यः करोत्यत्र सन्देहं स याति निर्यं ध्रुवम् नमामि दूतं रामस्य सुगतं च सुरद्रुमं पीनवृत्त महाबाहुं सर्वशत्रुनिबर्हणं नानारत्न समायुक्त कुण्डलादि विभूषितं सर्वदाभीष्टदातारं सतां वै दृढमाहवे वासिनं चक्रतीर्थस्य दक्षिणस्थ गिरो सदा तुंगाम्बोधितरङ्गस्य वातेन परिशोभिते नानादेशागतः सभक्तिः सेव्यमानं नृपोत्तमः धूपदीपादि नैवेद्यः पंचखाद्यस्य शक्तितः भजामि श्री हनुमन्तं हेमकान्ति समप्रभं व्यासतीर्थ यतीन्द्रेण पूजितं प्रणिधानतः त्रिवारं यः पठे नित्यं स्तोत्रं भक्त्यादिजोत्तमः वाञ्छितं लभतेऽभीष्टं षण्मासाभयन्तरे खलु पुत्रार्थी लभते पुत्रं यशोर्थी लभते यशः विद्यार्थी लभते विद्यां धनार्थी लभते धनं सर्वथा मास्तु सन्देहो हरिः साक्षी जगत्पतिः यः करोत्यत्र सन्देहं स याति निर्यं ध्रुवम् नमामि दूतं रामस्य सुगतं च सुरद्रुमं पीनवृत्त महाबाहुं सर्वशत्रुनिबर्हणं नानारत्न समायुक्त कुण्डलादि विभूषितं सर्वदाभीष्टदातारं सतां वै दृढमाहवे वासिनं चक्रतीर्थस्य दक्षिणस्थ गिरो सदा तुंगाम्बोधितरङ्गस्य वातेन परिशोभिते नानादेशागतः सभक्तिः सेव्यमानं नृपोत्तमः धूपदीपादि नैवेद्यः पंचखाद्यस्य शक्तितः भजामि श्री हनुमन्तं हेमकान्ति समप्रभं व्यासतीर्थ यतीन्द्रेण पूजितं प्रणिधानतः त्रिवारं यः पठे नित्यं स्तोत्रं भक्त्यादिजोत्तमः वाञ्छितं लभतेऽभीष्टं षण्मासाभयन्तरे खलु
पुत्रार्थी लभते पुत्रं यशोर्थी लभते यशः विद्यार्थी लभते विद्यां धनार्थी लभते धनं सर्वथा मास्तु संदेहो हरिः साक्षी जगत्पतिः यः करोत्यत्र संदेहं स याति निर्यं ध्रुवम् नमामि दूतं रामस्य सुगतं च सुरद्दुमं पीनवृत्तमहाबाहुं सर्वशत्रुनिबर्हणं नानारत्नसमायुक्त कुण्डलादिविभूषितं सर्वदाभीष्टदातारं सतां वै दृढमाहवे वासिनं चक्रतीर्थस्य दक्षिणस्थगिरो सदा तुङ्गाम्बोधितरङ्गस्य वातेन परिशोभिते नानादेशागतः सभक्तिः सेव्यमानं नृपोत्तमः धूपदीपादिनैवेद्यः पञ्चखाद्यस्य शक्तितः भजामि श्रीहनुमन्तं हेमकान्तिसमप्रभं व्यासतीर्थयतीन्द्रेण पूजितं प्रणिधानतः त्रिवारं यः पठे नित्यं स्तोत्रं भक्त्यादिजोत्तमः वाञ्छितं लभतेऽभीष्टं षण्मासाभयन्तरे खलु पुत्रार्थी लभते पुत्रं यशोर्थी लभते यशः विद्यार्थी लभते विद्यां धनार्थी लभते धनं सर्वथा मास्तु संदेहो हरिः साक्षी जगत्पतिः यः करोत्यत्र संदेहं स याति निर्यं ध्रुवम् नमामि दूतं रामस्य सुगतं च सुरद्दुमं पीनवृत्तमहाबाहुं सर्वशत्रुनिबर्हणं नानारत्नसमायुक्त कुण्डलादिविभूषितं सर्वदाभीष्टदातारं सतां वै दृढमाहवे वासिनं चक्रतीर्थस्य दक्षिणस्थगिरो सदा तुङ्गाम्बोधितरङ्गस्य वातेन परिशोभिते नानादेशागतः सभक्तिः सेव्यमानं नृपोत्तमः धूपदीपादिनैवेद्यः पञ्चखाद्यस्य शक्तितः भजामि श्रीहनुमन्तं हेमकान्तिसमप्रभं व्यासतीर्थयतीन्द्रेण पूजितं प्रणिधानतः त्रिवारं यः पठे नित्यं स्तोत्रं भक्त्यादिजोत्तमः वाञ्छितं लभतेऽभीष्टं षण्मासाभयन्तरे खलु पुत्रार्थी लभते पुत्रं यशोर्थी लभते यशः विद्यार्थी लभते विद्यां धनार्थी लभते धनं सर्वथा मास्तु संदेहो हरिः साक्षी जगत्पतिः यः करोत्यत्र संदेहं स याति निर्यं ध्रुवम् नमामि दूतं रामस्य सुगतं च सुरद्दुमं पीनवृत्तमहाबाहुं सर्वशत्रुनिबर्हणं नानारत्नसमायुक्त कुण्डलादिविभूषितं सर्वदाभीष्टदातारं सतां वै दृढमाहवे वासिनं चक्रतीर्थस्य दक्षिणस्थगिरो सदा तुङ्गाम्बोधितरङ्गस्य वातेन परिशोभिते नानादेशागतः सभक्तिः सेव्यमानं नृपोत्तमः धूपदीपादिनैवेद्यः पञ्चखाद्यस्य शक्तितः भजामि श्रीहनुमन्तं हेमकान्तिसमप्रभं व्यासतीर्थयतीन्द्रेण पूजितं प्रणिधानतः त्रिवारं यः पठे नित्यं स्तोत्रं भक्त्यादिजोत्तमः वाञ्छितं लभतेऽभीष्टं षण्मासाभयन्तरे खलु पुत्रार्थी लभते पुत्रं यशोर्थी लभते यशः विद्यार्थी लभते विद्यां धनार्थी लभते धनं सर्वथा मास्तु संदेहो हरिः साक्षी जगत्पतिः यः करोत्यत्र संदेहं स याति निर्यं ध्रुवम् नमामि दूतं रामस्य सुगतं च सुरद्दुमं पीनवृत्तमहाबाहुं सर्वशत्रुनिबर्हणं नानारत्नसमायुक्त कुण्डलादिविभूषितं सर्वदाभीष्टदातारं सतां वै दृढमाहवे वासिनं चक्रतीर्थस्य दक्षिणस्थगिरो सदा तुङ्गाम्बोधितरङ्गस्य वातेन परिशोभिते नानादेशागतः सभक्तिः सेव्यमानं नृपोत्तमः धूपदीपादिनैवेद्यः पञ्चखाद्यस्य शक्तितः
भजामि श्रीहनुमन्तं हेमकान्तिसमप्रभं व्यासतीर्थयतीन्द्रेण पूजितं प्रणिधानतः त्रिवारं यः पठेत् नित्यं स्तोत्रं भक्त्यादिजोत्तमः वाञ्छितं लभतेऽभीष्टं षण्मासाभयन्तरे खलु पुत्रार्थी लभते पुत्रं यशोर्थी लभते यशः विद्यार्थी लभते विद्यां धनार्थी लभते धनं सर्वथा मास्तु सन्देहो हरिः साक्षी जगत्पतिः यः करोत्यत्र सन्देहं स याति निर्यं ध्रुवम् नमामि दूतं रामस्य सुगतं च सुरद्रुमं पीनवृत्तमहाबाहुं सर्वशत्रुनिबर्हणं नानारत्नसमायुक्त कुण्डलादिविभूषितं सर्वदाभीष्टदातारं सतां वै दृढमाहवे वासिनं चक्रतीर्थस्य दक्षिणस्थगिरो सदा तुङ्गाम्बोधितरङ्गस्य वातेन परिशोभिते नानादेशागतः सभक्तिः सेव्यमानं नृपोत्तमः धूपदीपादिनैवेद्यः पञ्चखाद्यस्य शक्तितः भजामि श्रीहनुमन्तं हेमकान्तिसमप्रभं व्यासतीर्थयतीन्द्रेण पूजितं प्रणिधानतः त्रिवारं यः पठेत् नित्यं स्तोत्रं भक्त्यादिजोत्तमः वाञ्छितं लभतेऽभीष्टं षण्मासाभयन्तरे खलु पुत्रार्थी लभते पुत्रं यशोर्थी लभते यशः विद्यार्थी लभते विद्यां धनार्थी लभते धनं सर्वथा मास्तु सन्देहो हरिः साक्षी जगत्पतिः यः करोत्यत्र सन्देहं स याति निर्यं ध्रुवम् नमामि दूतं रामस्य सुगतं च सुरद्रुमं पीनवृत्तमहाबाहुं सर्वशत्रुनिबर्हणं नानारत्नसमायुक्त कुण्डलादिविभूषितं सर्वदाभीष्टदातारं सतां वै दृढमाहवे वासिनं चक्रतीर्थस्य दक्षिणस्थगिरो सदा तुङ्गाम्बोधितरङ्गस्य वातेन परिशोभिते नानादेशागतः सभक्तिः सेव्यमानं नृपोत्तमः धूपदीपादिनैवेद्यः पञ्चखाद्यस्य शक्तितः भजामि श्रीहनुमन्तं हेमकान्तिसमप्रभं व्यासतीर्थयतीन्द्रेण पूजितं प्रणिधानतः त्रिवारं यः पठेत् नित्यं स्तोत्रं भक्त्यादिजोत्तमः वाञ्छितं लभतेऽभीष्टं षण्मासाभयन्तरे खलु पुत्रार्थी लभते पुत्रं यशोर्थी लभते यशः विद्यार्थी लभते विद्यां धनार्थी लभते धनं सर्वथा मास्तु सन्देहो हरिः साक्षी जगत्पतिः यः करोत्यत्र सन्देहं स याति निर्यं ध्रुवम् नमामि दूतं रामस्य सुगतं च सुरद्रुमं पीनवृत्तमहाबाहुं सर्वशत्रुनिबर्हणं नानारत्नसमायुक्त कुण्डलादिविभूषितं सर्वदाभीष्टदातारं सतां वै दृढमाहवे वासिनं चक्रतीर्थस्य दक्षिणस्थगिरो सदा तुङ्गाम्बोधितरङ्गस्य वातेन परिशोभिते नानादेशागतः सभक्तिः सेव्यमानं नृपोत्तमः धूपदीपादिनैवेद्यः पञ्चखाद्यस्य शक्तितः भजामि श्रीहनुमन्तं हेमकान्तिसमप्रभं व्यासतीर्थयतीन्द्रेण पूजितं प्रणिधानतः त्रिवारं यः पठेत् नित्यं स्तोत्रं भक्त्यादिजोत्तमः वाञ्छितं लभतेऽभीष्टं षण्मासाभयन्तरे खलु पुत्रार्थी लभते पुत्रं यशोर्थी लभते यशः विद्यार्थी लभते विद्यां धनार्थी लभते धनं सर्वथा मास्तु सन्देहो हरिः साक्षी जगत्पतिः यः करोत्यत्र सन्देहं स याति निर्यं ध्रुवम् इति श्री व्यासतीर्थविरचितं श्री हनुमत्स्तोत्रं श्री हनुमतार्पणमस्तु। ओम हनुमते नमः।